हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 30 श्लोका 4. त्वं काश्यपे तपसि सन्निदधत्तदानीं त्वं काश्यपे तपसि सन्निधधत्तदानीं प्राप्तः असि प्राप्तोऽसि गर्भम् अदितेः प्रणुतो विधात्रा प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा त्वं काश्यपे तपसि सन्निधधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा त्वं काश्यपे तपसि सन्निधधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा. प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं त्वं काश्यपे तपसि सन्निधधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं त्वं काश्यपे तपसि सन्निधधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं त्वं काश्यपे तपसि सन्निधधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं त्वं काश्यपे तपसि सन्निधधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं